श्रीमद्भागवतम् पुराणममलम् यद्वैष्णवानाम् प्रियम् यस्मिन् पारमहंस्यमेकममलम् ज्ञानम् परम् गीयते तत्र ज्ञानविरागभक्तिसहितम् नष्टममाविष्कृतम् तच्छृण्वन् विपठन् विचारण परो भक्त्या विमुच्येन्नरः कस्मै येन विभाषितोऽयमतुलो ज्ञानो प्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा योगीन्द्राय तदात्मनाथ भगवद्भ्राताय कारुण्यत तत्शुद्धम् विमलम् विशोकममृतम् सत्यम् परम् धीमहि नमस्तस्मै भगवते वासुदेवाय साक्षिणे येदम् कृपया कस्मै व्यासचक्षे मुमुक्षवे योगीन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसार सर्पदष्टम् यो विष्णुरातममुचत् भवे भवेथा भक्ति पादयोस्तव जायते तथा कुरुष्व देवेशा नाथस्त्वम् नो यतः प्रभो नाम संकीर्तनम् यस्य सर्वपापप्रणाशनम् प्रणामो दुःखशमनस्तम् नमामि हरिम् परम् भवे भवेथा भक्ति पादयोस्तव जायते तथा कुरुष्व देवेश नाथस्त्वम् नो यतः प्रभो नाम संकीर्तनम् यस्य सर्वपापप्रणाशनम् प्रणामो दुःखशमनस्तम् नमामि हरिम् परम् तम् नमामि हरिम् परम् तम् नमामि हरिम् परम्। जय जय श्रीमद्भागवते महापुराणे वैयासिकमष्टादशसहस्रम् परम् संहितायाम् द्वादशस्कन्धे त्रयोदशोऽध्याय इति द्वादशस्कन्धः समाप्तः सम्पूर्णोऽयम् ग्रन्थः त्वदीयम् वस्तु गोविन्द तुभ्यमेव समर्पये तेन त्वदङ्घ्रिकमले रतिम् ये यच्च शाश्वतीम् श्रीहरये नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। भक्तवत्सल भगवान को लक्ष्मीनारायण भगवान को यज्ञ पुरुषोत्तम भगवान को मुक्तिनारायण भगवान को अर्थ विग्रह भगवान को श्रीमद्भागवत महापुराण को सप्ताहन महायज्ञ को दिवंगत आत्मा को काश्यप गोत्र का संपूर्ण पितृहरु को संपूर्ण भक्त भागवत हरु को आचार्य चरण को जय जय श्रीमन्नारायण जय जय श्री राधे गगनसुत्रम् मेघवर्णम् सुवाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिभिर्ध्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम् मेघश्यामम् पीतकौशेयवासम् श्रीवासाङ्कम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकायताक्षम् विष्णुम् वन्दे सर्वलोकैकनाथम् सशङ्खचक्रम् सकिरीटकुण्डलम् सपीतवस्त्रम् सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् वनमालिगदे साङ्गी सङ्खी चक्रे च नन्दके श्रीमान्नारायणो विष्णुः वासुदेव विरक्षतु वनमालिगदे साङ्गी सङ्खी चक्रे च नन्दके श्रीमान्नारायणो विष्णुः वासुदेव विरक्षतु श्रीवासुदेव विरक्षतु ॐ नमः इति श्रीपरवासुदेवः अथ श्रीविष्णुसहस्रनाम स्तोत्रम् प्रारम्भः। ॐ विश्वं विष्णुवशरकारो भूतवाद्य भवद्प्रभुः
भूतकृत् भूतविद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानं परमागतिः अव्यय पुरुषः साक्षी चित्रज्योतिरेव च योगयोगविदां नीता प्रधान पुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिनिरव्ययः शम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः स्वयंभो शम्भुरादित्य पुष्कराक्षो महास्वनः विधाता धातुरोत्तमः आप्तमेव ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्म मनुस्पष्ट स्थविष्ट स्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो रोहिताक्ष प्रतरतः प्रभूत श्रीककुतामा पवित्रं मंगलं परम् ईशाना प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रम क्रमः अनुत्तमो दुराधरस कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अहस्संवत्सरो व्याल प्रत्यय सर्वदर्शनः अधः सर्वेश्वर सिद्ध सिद्धि सर्वादुरच्युत निशाकपिरमे आत्मा सर्वयोग विनिश्रितः वसुर्वसुमनः सत्य समाख्यं समितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषकृतिः रुद्रो बहुशिरा वभ्रुर्विश्वयोनि शुचिश्रवाः अमृता शाश्वतस्थाणु वरारोहो महतपाः सर्वदा सर्वविद्वानो विश्वक्षेणो जनार्दनः वेदो वेदविदाभ्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्थंश्च चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामना प्रांशु अमोघ शुचिरोजितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो मौषाो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपु श्रीमान् अमेयात्मा मातृदे महेश्वासो महीभरता श्रीवासतां हरिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभसुतकाः पद्मनाभः प्रजापतिः अमृतो सर्वदि सिंहः सन्धाता सन्निमास्तिरः अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिः गुरु गुरुतमो राम सत्य सत्य पराक्रमः निमिषो निमिष सर्गी वाचस्पतिरुदारदिः अग्रणी ग्रामणि श्रीमान्ययो नेता समीरणः सहस्रमूर्ध विश्वात्म सहस्राक्ष सहस्रवात् आवर्तनो निवृत्तात्मा संवृत्ता संप्रमर्दनः अहसंवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृता साधुर्जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट श्रितके शुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धिसाधनः वृषारि वृषभो विष्णुर्वृषपर्वा विश्वोधरः वर्तनो वर्तमानस्तातिविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महीन्द्रो वसुदो वसुः नैकरूपप्रियद्रूपा शितिविष्टप्रकाशनः धृतिधरः प्रकाशात्मा प्रतापनः हृद्यस्पष्टाक्षरमन्त्रचन्द्रांशुर्भास्करद्युतिः अमृतांशुर्भवो भानु शशबिन्दुः औषधं जगतः सेतु सत्यधर्मा पराक्रमः भूतभव्यभवन्नाथ पवन पावनो नलः कामः कामकृतान्त काम कामप्रद प्रभो युगादिकृयुगावर्तो नैकमायो मासनः अदृश्यो व्यक्तरूपस्य सहस्रविधनन्तजित् शिष्टो विशिष्ट शिष्टेष्ट शिखण्डीनौ सोभिषः क्रोधः क्रोधकृतर्ता विश्वबाहुर्मयीधरः अच्युता प्रदिता प्राण प्राणदो वासवानुजः अपां निजरधिष्ठानाम् अपमत्ता प्रतिष्ठितः
स्कन्दस्कन्दधरो दूर्यो वरदो वायुवाहनः वासुदेव प्रियरमानुरादिदेवा पुरन्दरः अशोकस्तारणस्तारशूरशौरीजनेश्वरः अनुकूलसदावर्त पद्मी पद्मनिवेक्षण पद्मनाभो रवीन्द्राक्ष पद्मगर्भशरीरवे महतेतो वृद्धात्माक्षो गरुडध्वजः अतुलशरवो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीमान् समितिञ्जयः दीक्षरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवाचो मनो देवा श्रीगर्भा परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुवः व्यवसाय व्यवस्थान संस्थान स्थानतो ध्रुवः परजी परम स्पष्ट दुष्टपुष्ट सुवेक्षणः रामो विरामो विरजो मार्गो नेयुनयोदयः वीरशक्तिमतां चैत्रो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणदः प्रणवपितुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुष्टुदर्शन काल परमेष्ठी परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार स्थावर स्थानो प्रमाणं बीजमव्ययम् अर्थो नत्वमः कोशो महाभोगो महाधनः अनिर्वीण तविष्टो गुरुधर्मयूपो मामभः नक्षत्रनेमि नक्षत्री क्षमो श्याम समीहनः यज्ञैर्यो मयैजस्य क्रतुसत्रं शताङ्गरिः सर्वदर्शिनिमेतात्मा सर्वज्ञो ज्ञानमुत्तमम् सुगता सुमुखा सूक्ष्म सुघोष सुगत सुरे मनो आलोचित क्रोधो वीरबाहुर्विदारणः शापन सावसो व्यापी नैकात्मा नैककर्मवेत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मी सरसक्षरमक्षरम् अविज्ञात सहस्रांशो विधाता कृतवक्षणः भवस्तनेमि शस्तस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवविद्गुरुः उत्तरो गोपते गोप्ता ज्ञानगम्य पुरातनः शरीरभूतवेदोक्ता कपीन्द्रो भूरिदक्षिणः सोमकोमृतपः सोम पुरुजित् पुरुषोत्तमः विनयोजय सत्यसन्धो दाशार्हः शाश्वताम्बरिः दीर्घो विनयिता साक्षी मुत्कुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महाः स्वाभाव्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यरामा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदाश्रितसाध्यक्षो महाशृङ्गकृताम्बरेत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्योगवीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोचिता कृष्णो क्रीडाशङ्करशनोद्भिदः वरुणो वारुणो वृक्ष पुष्कराख्यो महामनाः भगवान् बलहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य स्वैष्णुर्गतिसत्तमः सुधन्याखण्डपरशु दारुणो द्रविणप्रदः दिविस्त्रिक्सर्वदैव्यासो वाचस्पतिरयो निजः सुमेधामेतदोदन्य सत्यमेधाधराधरः तेजो वृषोदधिधर सर्वशस्त्राधिताम् स्रष्टा सह पापनाशनः सङ्घ्रविनन्दकी तत्त्वे सर्वधन्मागरागरः रथाङ्गपाणिरशोभ्य सर्वप्रहरणायुधः श्रीसर्वकारणायुध ॐ नमः।